मित्रों नमस्कार। नागपंचमी के दिन काल सर्प दोष निवारण के लिए नाग स्तोत्र के 11 पाठ श्रवण करने से नाग दोष से मुक्ति प्राप्त होती है। नाग स्तोत्र का पाठ श्राद्ध पक्ष में एवं श्रावण मास में अवश्य श्रवण करना चाहिए। आइए हिंदी अर्थ सहित प्रस्तुत करते हैं। नाग स्तोत्रम। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः विलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। आज इस स्तोत्र के 11 पाठ श्रवण करें, आपको निश्चित ही काल सर्प दोष से मुक्ति प्राप्त होगी। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।